Invocando então serenidade para esse novo ano, muita prosperidade para esse espaço lindo. Om Narada Uvacha Pranamya Shirasa Devam Gauriputram Vinayakam Bhaktavasam Smare Nityam Ayukhamarta Siddhaye Prathamam Vakratundam Cha Ekadantam Dvitiyakam Tritiyam Krishna Pingaksham Gajavakram Chaturdhakam Lambodaram Panchamancha Shashtam Vikatameva Cha Saptamam Vikhnarajam Cha Dhumravarnam Tathashtamam Navamam Bhalachandram Cha Dashamam Tu Vinayakam Ekadasham Ganapatim Dvadasham Tu Gajananam Dvadashaitani Namani Trisandhyam Yah Pathe Naraha Nacha Vighna Bhayam Tasya Sarvasiddhikaram Prabho Vidyarthi Labhate Vidyam Dhanarthi Labhate Dhanam Putrarthi Labhate Putram Moksharthi Labhate Gatim Japet Ganapati Stotram Shadbhirma Saifpalam Labhet Samvatsarena Siddhincha Labhate Natra Samshayaha Ashtabhyo Brahmanebhyascha Likhitva Yas Samarpayet Tasya Vidya Bhavet Sarva Ganeshasya Prasadataha Iti Narada Purane Sankatanashana Ganesha Stotram Sampurnam. Namaste Sharade Devi Kashmira Puravasini Tvamaham Prarthaye Nityam Vidyadanam Cha Dehi Me Yashatha Dharana Medha Vagdevi Vidivallabha Bhakta Jihvagra Sadana Shamadhi Gunadayini Namami Yaminim Natha Lekhalam Krita Kumtalam Bhavanim Bhavasantapa Nirvapana Sudhanadim Bhadrakayai Namo Nityam Saraswatyai Namo Namaha Veda Vedanga Vedanta Vidyasthanebhya eva cha Brahma Swarupa Parama Jyotirupa Sanatani Sarva Vidya Videviya Tasyai Namo Namaha Yaya Vina Jagat Sarvam Shashvat Jivamritam Bhavet Jnanadhideviya Tasyai Saraswatyai Namo Namaha Yaya Vina Jagat Sarvam Mukhamummattavatsada Ya Devi Vagadhishthatri Tasyai Vanyai Namo Namaha Iti Sharadastotram Samaptam. Namastestu Mahamaye Shri Pithe Surapujite Shankha Chakra Gada Haste Mahalakshmi Namostute Namaste Garudarudhe Ola Surabhayankari Sarva Papa Hare Devi Mahalakshmi Namostute Sarvajñe Sarvavarade Sarvadushta Bhayankari Sarvadukkha Hare Devi Mahalakshmi Namostute Siddhi Buddhi Prade Devi
भुक्तिमुक्तिप्रदायिनि मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तुते आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्माता महालक्ष्मी नमोऽस्तुते महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितं त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा इति महालक्ष्म्यष्टकं सम्पूर्णम्। अनंत संसार समुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्य साम्राजद पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कवित्ववाराशिनि शाकराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्यां दूरीकृतानम्रविपत्ततिभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नताययो श्रीपतितां समीयुः कदाचिदप्याशु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नाडीकनिकाशपदावृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टगतिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नृपालिमौलिव्रजरत्नकान्ति सरिद्विराजच्छकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याद्विसंशोषणमाधवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां समाधिषट्कप्रगतैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधवाङ्घ्रिस्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वार्चापरानामखिलेष्पदाभ्यां स्वाहा सहायक्षगुरन्धराभ्यां स्वान्ताच्छभावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां
वैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां द्रुतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् इति गुरुपादुकस्तोत्रं समाप्तम्। रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनम् जातीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयामि देवशुपते हरिकल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं ब्रह्मफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा ह्येतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मा त्वं गिरिजामतिः सहचराः प्राणः शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरः यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो जय जय करुणाब्धे श्रीमहादेव शम्भो। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति।
Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Reverenciamos a linhagem de mestres que se inicia como sempre auspicioso Deus Shiva, passa por Shankaracharya e se estende até as nossas mestas. Namastê. Namastê.